नमस्ते स्नेहित श्री, श्री स्तोत्रम् प्रातः स्मरामि रमयसहवेङ्कटेशं मन्दस्मितं मुखसरोरुहकान्तिरम्यं माणिक्यकान्तिविलसन्मुकुटो धृपुण्ड्रं पद्माक्षलक्षमणिकुण्डलामण्डितां गम् प्रातर्पजामि कररम्यसुशङ्खचक्रं भक्ताभयप्रदकटिस्थलदत्तपानिं श्रीवत्सकौस्तुबलसण्मणि काञ्चनाड्यं पीताम्बरं मदनकोटिसुमोहनाङ्गम् प्रातर्नमामि परमात्मपदारविन्दमानन्दसान्द्रनिलयं मणिनूपूराढ्यम् एतत् समस्तजगतामिति दर्शयन्तं वैकुण्ठमत्रभजतां करपल्लवेन व्यासराजयतिप्रोक्तं श्लोकत्रयमिदं शुभं प्रातःकाले पटेद्यस्तु मुच्यते नरः इति श्रीव्यासराजश्रीचरणाविरचितं श्रीश्रीनिवासस्तोत्रम् 고빈다 고빈다 ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಅಂಡ್ ಕಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು